वार्ता संस्कृतं प्रति स्वागतम् इयमत्र दुर्गा आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी तथा चैनीस् प्रेसिडेंट शी जिनपिंग च अद्य मेलनं करिष्यति। ब्रिक्स उच्चकोटिस्थाने रष्यायां कजाख्स्थाने वेदिकायां भविष्यति उभयोः मेलनम्। महाराष्ट्रायां निर्वाचन अङ्कतया शिवसेना एकनाथ शिंदे विभागेन स्थानार्थिजनानाम् आवली बहिः प्रेक्षिता अस्ति। 45 जनानां प्रथम स्थानार्थी आवली प्रख्यापिता अस्ति। रഷ്യन् सैनिक विभागे अनिवार्यतया उद्योगं क्रियमाणानां भारतीयानां प्रत्यागमनम् अनिवार्यमिति प्रधानमन्त्री नरेन्द्र मोदी रष्या राष्ट्रस्य प्रेसिडेंट व्लादिमीर पुटिन वर्येण साकं प्रवृत्तिमेलने प्रधानमन्त्रिणा आവശ്यम् उन्नीतमस्ति। वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी तथा चैनीस् प्रेसिडेंट शी जिनपिंग च अद्य मेलनं करिष्यति। 5 वर्षात् परं भवति एतयोः मेलनं। ब्रिक्स उच्चकोटिस्थाने रष्यायां कजाख्स्थाने वेदिकायां भविष्यति उभयोः मेलनं। भारत-चीना सीमाप्रदेशे सेनायाः प्रतिगमनधारणायाः परं प्रवर्तमानं मेलनं भवति इदम्। महाराष्ट्रायां निर्वाचन अङ्कतया शिवसेना एकनाथ शिंदे विभागेन स्थानार्थिजनानाम् आवली बहिः प्रेक्षिता अस्ति। 45 जनानां प्रथम स्थानार्थी आवली प्रख्यापिता अस्ति। बीजेपी दलेन पूर्व एव 99 जनानां स्थानार्थी आवली प्रसिद्धीकृता आसीत्। 88,200 नियमसभा निर्वाचनक्षेत्रे महाराष्ट्र पूर्वं भाजपायाः प्रथमाजरस्य सूच्यां 99 जनाः समाविष्टाः आसन्। तदनन्तरं एकादश विभागं स्थानार्थी आवली प्रकाशिता। 45 जनाः स्थानार्थी आवलिः आसीत् अद्य प्रकाशिता अस्ति। 41 जनाः सीटिंग MLA नेतृजनाः सन्ति। सर्वकारनिर्माणे रूपीकृत सिण्डासः स्थितवन्तः सर्वेभ्यः स्थानं दत्तमासीत्। पञ्चगडी मण्डलात् एकनाथ शिंदे पुनरपि मत्सरयत्। स्थानार्थी आवली प्रकाशनेन कठिनस्पर्धा भविष्यति इति व्यक्तम् अकरोत्। वार्तादलं जनम्। बांग्लादेशे पुनरपि कलापं वर्तते। प्रेसिडेंट मोहम्मद शहाबुद्दीन वर्यस्य निष्कासनम् इति आവശ്यम् उन्नीतं भवति कलापमिदं। पूर्वतन प्रधानमन्त्री शेख हसीना स्वयं स्थाननिष्कासनं कृतवती इति अहं न जानामि इति प्रेसिडेंट मोहम्मद शहाबुद्दीन वर्यस्य परामर्शस्य पश्चात् भवति नूतनकलापकार्यक्रमः। रष्यन् सैनिकविभागे अनिवार्यतया उद्योगं क्रियमाणानां भारतीयानां प्रत्यागमनम् अनिवार्यमिति प्रधानमन्त्री नरेन्द्र मोदी रष्या राष्ट्रस्य प्रेसिडेंट व्लादिमीर पुटिन वर्येण साकं प्रवृत्तिमेलने प्रधानमन्त्रिणा आവശ്यम् उन्नीतमस्ति। प्रधानमन्त्री नरेन्द्र मोदी पुटिन वर्येण क्रियात्मक चर्चाः प्रवृत्ताः इति विदेशकार्यवक्ता अवोचत्। वैविध्यविषयेषु प्रधानमन्त्रिणां पुतिन इत्यनेन चर्चाः कृताः। एतेषु महत्त्वपूर्णं यत् सैन्यसेवायां नियुक्ताः एव पुनः प्रेक्षिताः भवेयुताः इति आग्रहः। 20 भारतजनाः सह रूसीदेशे सेनायाः कृते कार्यं करोति इति ज्ञातुं देशस्य विभिन्नेभ्यः भागेभ्यः तेषां नियुक्ताः अभवत्। केरलतः एव वञ्चनां कृत्वा रूसीदेशे आगतः मलयाळी हतः। त्रिशूरस्य स्वदेशी सन्दीप चन्द्रनः वधः अभवत्। असहायरूपेण रूसीदेशे सेनासेवां कुर्वन्तः जनाः स्वदेश प्रत्यागतवन्तः नरेन्द्र मोदी पूर्वमेव आविशेत्। अस्मिन् विषये न विलम्बेन स्वीकृताः स्वीकरोत्। Prime Minister's first formal engagement of the day was a bilateral meeting with President Vladimir Putin, the host of the 16th BRICS summit. The meeting took place in the Governor's Palace, and the two leaders discuss the progress made in bilateral relations since the 22nd annual summit between them, which was held in July this year in Moscow. This happens to be the Prime Minister's 7th visit to Russia over the last 10 years and his second visit to Russia this year. शीघ्रमेव प्रभावी उभयः क्रियन्ते विदेशकार्यमन्त्रालयं सूचयत्। वार्तादलं जनम्। कानाडादेशे वासं कृतवतां खालिस्तान आतङ्कवादी जनानाम् आवली भारतेन 5 राष्ट्रेभ्यः प्रदास्यति।
ഓസ്ട്രേലിയ, കാനഡ, ന്യൂസിലൻഡ്, ബ്രിട്ടൻ, अमेरिका एतेषां पञ्चराज्याणां मेलनं भवति 5Y सीमाप्रदेशम् अतिरिच्य विद्यमान अक्रमस्य तथा आतङ्कवादप्रक्रमम् अपि निरीक्षणं कर्तुं विद्यमानं संविधानं भवति 5Y जस्टिस् ड्यूडोः उभयस्वरूपं प्रदर्शयितुम् एव अनेन प्रक्रमेण भारतस्य लक्ष्यम्। बंगाल समुद्रे रूपीकृत धनानामक प्रचण्डवायुः प्रवाहात् पश्चात् 5,000-अधिकः दुर्दाश्वासस्थानार्थी सज्जं कृत्वा ओडिशा राज्यं 10,00,000 अधिकानां जनानां परिवर्तनं करणीयं भवति इति निर्णयः। ओडिशा पश्चिमबंगाल राज्ययोः शुक्रवासरपर्यन्तम् अतिवृष्टिः भविष्यति इति वातावरणविभागस्य सूचना अस्ति। मुम्बै भीकराक्रमणस्य सूत्रधारं तहावूर् राणां भारतं प्रति आनयिष्यति। डिसेम्बर् मासस्य अन्तिमे एतं भारतम् आनयितुं शक्यते इति साध्यता वर्तते। सेप्टेम्बर् मासस्य 23 दिनाङ्के तहावूर् राणायाः अपील् US सर्क्यूट् न्यायालयेन तिरस्कृतमासीत्। मुम्बै भीकराक्रमणस्य प्रमुखः सूत्रधारः भवति तहावूर् राणा। मुम्बै उद्घूर्णता अभियोगस्य मुख्यसूत्रधारः अस्ति तहावूर् राणा। 90-द्विसहस्रे वर्षे अयं US रक्षकैः निबन्धे जातः। एकदशोत्तर-द्विसहस्रे शिकागो न्यायालयः आसैम कारागारदण्डं विदत्तः। परं दण्डिकं दूषकं भारतं प्रति आनेतुं प्रयत्नं प्रारब्धम्। अमेरिकायाः जनपदन्यायालये अनेन समर्पितं परिवेदनं निराकृतं। पश्चात् US सर्क्यूट् कोर्ट् च प्रगत ऑगस्ट 15 दिनाङ्के अस्य परिवेदनं निराकरोत्। पश्चात् US सर्क्यूट् न्यायालये समर्पित पुनः परिशोधना परिवेदनं सेप्टेम्बर् 23 दिनाङ्के विगणितुम् अभवत्। पश्चात् भारतपादकीनः आनयनाय प्रयत्नाः संवर्धिताः अकुर्वन्। विचारणन्यायालयेषु प्रमाणानां सान्निध्ये परिदेवनानि निराकृतानि सन्ति। राणा भारतं प्रत्यानेतुं नियमसमस्याः नास्ति, किन्तु सर्क्यूट् न्यायालयस्य पुनः परिशोधना परिवेदनं निराकृतविधिं विरुध्य सर्वोच्च न्यायालये परिवेदनाय अधिकं वर्तते। 45 दिनाभ्यन्तरे परिवेदनं करणीयम् इत्यस्ति व्यवस्था। अनेन हेतूनां डिसेम्बर् मासस्य अन्तिमपदं यावत् प्रतीक्षा करणीया एव। उद्घूर्णिता आक्रमणात् परं 90-द्विसहस्रे वर्षे डेविड् कॉल्मन् US रक्षकबन्धने अभवत्। अस्य प्रश्नकरणवेलायां प्राप्तविशदांशानाम् आधारे तहावूर् राणां प्रति अन्वेषणं निबद्धं। पादकीयदण्डिताः च। भारतम् आनीय परं मुम्बै उद्घूर्णिता आक्रमणम् अभियोगे विचारणा भवति। वार्तादलं जनम्। केरळराज्ये आरोग्यमेखलायाः प्रवर्तनसुगम सञ्चालनाय प्रणवीं प्रकल्पेत केन्द्रसर्वकारः 35 कोटि रूप्यकाणि अनुमित्य देशीय आरोग्य मिशन् विज्ञापनं प्रकाशित। स्वास्थ्यमेखलायाः विविधानां सञ्चालनाय भवति प्रणवी कल्पना प्रवृत्ता। केरळराज्ये स्वास्थ्यमेखला कठिनतरप्रतिसन्धिम् अभिमुखीक्रियते। स्वास्थ्यकेन्द्रेषु प्राथमिकसुविधां विना क्लिश्नन्ति रुग्णाः। मातॄणां बालानां सुरक्षाविधानाय प्रारब्धम् RCH पद्धति देशीय आरोग्यपद्धत्याः अर्बन् हेल्त् मिशन् इत्येतानां सञ्चालनाय केन्द्रसर्वकारः प्रणवीं प्रकल्पयत्। 35 कोटि रूप्यकाणि अनुमित्य देशीय स्वास्थ्यक्षेत्रं विज्ञापनं प्रकाशयत्। 24-द्विसहस्रात् 25-द्विसहस्रं यावत् प्रचलन् आर्थिकवर्षे केरलाय प्रकल्पितधनं यथासमयं प्रदाति केन्द्रसर्वकारः। नूतनसौधानां निर्माणाय, पौराणिकसौधानां नवीकरणाय च केन्द्रसर्वकारः NHM द्वारा केरळराज्याय धनम् अदात्। किन्तु केन्द्रसर्वकारेण अनुमितप्रणवीं केरळराज्यम् अन्यथा व्ययीकरोति इति आरोपणं शक्तं वर्तते। कारुण्यादिपद्धतीनां सञ्चालनाय केन्द्रविहितम् अवाप्नोति, किन्तु स्वास्थ्यकेन्द्रेभ्यः कोटिरूप्यकाणि राज्यसर्वकारेण ऋणदेयकं प्रदातुम् अस्ति इत्यतः पद्धतिसञ्चालनाय विघ्नम् अनुभवति। वार्तादलं जनम्। विश्वसंस्कृतप्रतिष्ठानस्य तथा देहली केन्द्रसंस्कृतसर्वकलाशालायाः च सहयोगेन कालडी शङ्करज्योतिकेन्द्र आयोजिता शलाकापरीक्षा उद्घाटनम् अकरोत् वैस् चान्सलर् प्रोफेसर् गीताकुमारी। संस्कृतभाषायाः व्याकरणं, ज्योतिषं, वेदान्तं, न्यायं, साहित्यम्, अमरकोशम् इत्यादिषु विषयेषु शलाकामत्सरपरीक्षा सम्पन्ना। प्राचीनशास्त्रविज्ञानम् आधुनिकशास्त्रविज्ञानेन समन्वयेत इत्यभिप्रयति कालडी संस्कृतसर्वकलाशाला वैस् चान्सलर् प्रोफेसर् गीताकुमारी।
विश्वसंस्कृतप्रतिष्ठानस्य देहली केन्द्रसंस्कृतसर्वकलाशालायाः सहयोगे कालडी शङ्करज्योतिकेन्द्रे आयोजिता शलाघापरीक्षा उद्घाटनं कृत्वा भाषणा आसीत् वैस् चान्सलर्। जीवस्य समग्रमेखलायाः निबद्धयन् शास्त्रपठनरीति संस्कृतभाषायाः महत्त्वं वर्धयति महाशया दर्शयत्। विश्वसंस्कृतप्रतिष्ठानस्य राज्याध्यक्ष डॉक्टर पी.के. शङ्करनारायणाः उद्घाटनसभायाम् आध्यक्षत्वं निरवहत्। संस्कृतभारती दक्षिणक्षेत्र सेक्रेटरी हरीन्द्राः आशंसां व्याहरत्। परं संस्कृतभाषायाः व्याकरणं ज्योतिषं वेदान्तं न्यायं साहित्यम् अमरकोशम् इत्यादिषु विषयेषु शलाघापरीक्षा सम्पन्ना। संस्थान उपाध्यक्षः ए.वि. नारायणशर्मणः अध्यक्षतायां सम्पन्ने समापनसभायां केन्द्रसंस्कृतसर्वकलाशाला उन्नताधिकारसमिति अङ्गं डॉक्टर एम.वि. नटेशः विजयिभ्यः पुरस्कारम् अदात्। डॉक्टर पी.के. प्रदीप वर्मा, डॉक्टर ई.एन. ईश्वरन्, डॉक्टर सुधीश ओ.एस्, आर्. किरण्कुमार, डॉक्टर हरीश पी.एम् च भाषणम् अकुर्वन्। वार्तादलं जनम्। वार्तासंस्कृतमधुरसम्बद्धते अग्रिमवार्तासंस्कृतं श्वः सायं पादोन पञ्चवादने अधिकवार्तानां दृश्यानां कृते channeltv.com सन्दृश्यतां। शुभं भूयात्।